It starts with Y. E, it starts with the yeah. A. Yeah. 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 Oh, I thought it was like. व्यवस्थितौ तयोर्नवशमागच्छेत् तौ यस्य परिपन्थिनौ न प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः सम्भवः यज्ञः कर्म समुद्भवः वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देही